ॐ घण्टासंस्कारः। ॐ घण्टामन्त्रस्य रज्य ऋषिः गायत्रीछन्दः ब्रह्ममय सत्यदेवता घण्टाया पूजेन विनियोगः। ॐ ॐ जगतघण्टात्मने नमः। गन्धपुष्पं समर्पयामि। ॐ दुं भजध्वनिः मन्त्रमातः। ॐ नागारी चिह्नितां घण्टां रथाङ्गेन समन्वितां वदनां कुरुते नाशं जन्मर्मृत्युं भयस्य सह। अनेन पूजेन घण्टां स्थितं गरुडं क्रियते। ॐ एतद्गन्धपुष्पे ॐ आधारशक्त्यै नमः, प्रकृत्यै नमः, कूर्माय नमः, अनन्ताय नमः, ॐ पृथिव्यै नमः। तद् अर्घ्यं दत्त्वा वसुदेवमग्रवासी शिशुस्य परिसायिनि पूजार्थं देहि मे स्थानं गुहाणार्घ्यं धरित्रिमह्यं भैरवं प्रार्थयते। ॐ त्रिखादृष्टं महाकाय कल्पन्तं दहनोपम भैरवाय नमस्तुभ्यं अनुज्ञां दान्तुमाहर्षिं। ॐ एततः गन्धपुष्पे ॐ श्रीरुद्धिं आधारशक्तिकमलासनाय नमः। ॐ आसनमन्त्रस्य मेरुपुष्टऋषिः सुतलं छन्दं श्रीकुर्मदेवता अनन्तबीजं पृथिवीशक्तिं अन्तरिक्षव्यपम् आसनसिद्धाग्निर्वाहम्। ॐ आत्मासने कमलासनाय नमः। इति गन्धपुष्पं दत्त्वा ॐ पृथितया धृतालोका देहितं विष्णुना धृता पञ्चधारवा नित्यं पवित्रं मासनं करोमि। ॐ उत्तिष्ठन्तो भूतगणा सर्वोऽपि भूमिपालका भूतानामाविरोधेन पूजा कर्म करोम्यहम्। अपसर्वं तु ते भूता जे भूता भूमिसंस्थिता जे भूता विघ्नवत्वारो तेन सन्तु शुभाशया। राक्षसस्य विहासस्य वेतालस्य सरीसृपा अपसर्वं तु ते सर्वे पूजा कर्म करोम्यहम्। इति गुरुं प्रार्थयतेऽहं। वामे ॐ गुरुभ्यो नमः, परम गुरुभ्यो नमः, परापरगुरुभ्यो नमः, परमेष्ठिगुरुभ्यो नमः, दक्षिणे गणेशाय नमः, अग्रे ॐ दुर्गाय नमः, पृष्ठे ॐ क्षेत्रपालाय नमः, ऊर्ध्वे ॐ ब्रह्मणे नमः, मध्ये ॐ गणेशाय नमः, अधो ॐ अनन्ताय नमः। ॐ नमः सुदर्शनाय अस्त्राय फट। ॐ सुदर्शन महाज्वाला कोटिसूर्यसमप्रभ अज्ञानन्दस्य मे देवो विष्णो मार्गं प्रदर्शयते। ॐ ऐं क्लीं दिशं चक्रणवर्णामि नमः शक्राय स्वाहा। ॐ अग्नयं दिशं चक्रणवर्णामि नमः शक्राय स्वाहा। ॐ जाम्यं दिशं चक्रणवर्णामि नमः शक्राय स्वाहा। ॐ नरुतं दिशं चक्रणवर्णामि नमः शक्राय स्वाहा। ॐ वारुणीं दिशं चक्रणवर्णामि नमः शक्राय स्वाहा। ॐ वायव्यं दिशं चक्रणवर्णामि नमः शक्राय स्वाहा। ॐ ऐशान्यं दिशं चक्रणवर्णामि नमः शक्राय स्वाहा। ॐ ऊर्ध्वं दिशं चक्रणवर्णामि नमः शक्राय स्वाहा। ॐ अधं दिशं चक्रणवर्णामि नमः शक्राय स्वाहा। ॐ इन्द्रमां पातु दिगि पूर्वे अग्नये अग्निदेवता धम्मे शम्य सदा पातु नैऋत्यं नैऋत्यं प्रभुं पश्चिमे वरुण पातु वायवे वायुदेवता उत्तरे धनदः पातु ऐशान्यं ईश्वरं प्रभु ऊर्ध्वे पितामह पातु अधो अनन्तो विभूषदा एवं दशो दिशे रक्ष्यते कुर्वन्तो देवतागणा कुर्वन्तो देवतागणाम्।